महाभोगो महाधनः अनिर्विण्णस्तविष्टोपु धर्मयूपो महामकः नक्षत्रनेमि नक्षत्रे क्षमः क्षामः समीरणः यज्ञयज्ञो महेजश्च कृतस्तत्रं ददानमुत्तमं सुहृदस्मुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मत्स्यवसो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वस्ति रत्नगर्भोदनेश्वरः भूतमहेश्वरः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो सत्यसन्धो दाशारां सात्वतां पतिः जीवो विनयदाचार्य कृतज्ञो मेदिनीपतिः त्रिपदातिनगाङ्गतिः गुह्यो कबीरो गहनो गुप्तचक्रगदामालीहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुदन्वागण्ड परिशुद्धारुणो द्रविणप्रदः दिवक्स्मुक् सर्वदव्यासो वाचस्पतिरयो निजः श्रीरं श्रीशं श्रीनिवासं श्रीनिधि श्रीविभावनः श्रीधरं श्रीकरं श्रेय श्रीमान् लोकत्रयाशयः स्वच्छस्वङ्गशदानन्दो नन्दिज्योतिगणेश्वरः विजितात्मा विधेयात्मा सङ्कीर्ति चिह्न संशयः उदेन सर्वचक्षुरनीशशाश्वतस्थिरः भूषयो भूषणो भूति विशोकशोकनाशनः ब्रह्मविद्रामो महाकर्मा महादेवो मनोजवतीर्थकरो वसुरेनिवासप्रियामनः भूतावासो वासुदेव सर्वान् सुरयो नरः अनेकमूर्तिरव्यक्तः मानसो मान्यो लोकस्वामी तिलोदतुः समावर्तो निवृत्तात्मा दुर्जयो दुर्गभो दुर्गमो दुर्गोवादय शृङ्गी जयते सर्वविजयी सुवर्णबिन्दरक्षोभ्य सर्वभागीश्वरेश्वरः महारुदो महागर्भो महाभूतो महानिधिः कुन्दरकुन्दो प्रज्ञो शूद्रचारूणान्तर्शूद्रः सहस्राब्दी सप्तदिग्वा सप्तैदा सप्तवाहनः अमोदिनभूतिर्गो भयभुद्भयनाशनः रविलोचनः अनन्तोर्जभुग्भोक्ता सुखदो नैकदो गजः अनिर्विण्णसदामश्री लोकाधिष्ठामाद्भुतः सनातनतमं कपिलकपिलभ्यः स्वस्ति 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 दक्षिणः रौद्रकुण्डली चक्रे विक्रमोचितशासनः शब्दाधिका शब्दतः त्रिशिरक्षर्वरीकरः अक्रूरप्रेषलो दक्षो दक्षिणं क्षपिताम्बरः विद्वत्तमो वीतवयो पुण्यश्रवणकीर्तनः उद्धारणो दुष्टुपयो पुण्यो दुःस्वप्ननाशनः वीरः रक्षणं सन्तो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्तश्रेजितमन्योपयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिपूर्वो लक्ष्मी सुवीरो रुचराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः